अन्नदाता सुखी भव अन्नदाता सुखी भव देवराज्यसेव्यमानपावनाजिपङ्कजं व्यालयज्ञसूत्रबिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्ति तं दिगम्बरं काशिकापुरादिनाथकालभैरवम्बज भानुकोटिबास्परं भवाद्वितारकम्परं नीलकण्ठमीचितार्ददायकरङ्गलकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुरादिनाथकालवैरवं भजे शूलटङ्कपाशदण्डपानिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवक्रयं काशिकापुरादिनाथका यकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वनन्मनोग्नहेमकीर्दिनी सद्गटिं काशिकापुरादिनाथकालभैरवंबजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशोभिताङ्गमण्डलं काशिका पुरादिनाथकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पणाशनं करालदं स्ट्रमोक्षणं काशिकापुराधिनाथ कालभैरवम्भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपासनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकादरम्